भविष्यपुराणम् उत्तरपर्व 32-अधिकशततमोऽध्यायः। फाल्गुनपूर्णिमोत्सववर्णनम्। युधिष्ठिरोवाच किमर्थं फाल्गुनस्यान्ते पौर्णमास्यां जनार्दन उत्सवो जायते लोके ग्रामे ग्रामे पुरे पुरे। किमर्थं शेषवस्तस्यां गेहे गेहेतिवादिनः होलिका दीप्यते कस्मात् फाल्गुनान्ते किमुच्यते। उडाडेति च का संज्ञा शीतोष्णेति किमुच्यते। को ह्यस्यां पूज्यते देवः केनेयमवतारित किमस्यां क्रियते कृष्ण एतद्विस्तरतो वद। श्रीकृष्णोवाच आसीत् कृतयुगे पार्थ रघुर्नाम नराधिपः शूरः सर्वगुणोपतः प्रियवादी बहुश्रुतः। स सर्वां पृथिवीं जित्वा वशीकृत्य नराधिपान् धर्मतः पालयामास प्रजापुत्राणि वौरसान्। न दुर्भिक्षं न च व्याधिर्न कालमरणं तथा न धर्मरुचय पौरास्तस्मिञ्छासति पार्थिव। तस्यैवं शासतो राज्यं क्षात्रधर्मरतस्य वै। पौरा सर्वे समागम्य पाहि पाहीत्यथा ब्रुवन्। पौराऊचुः अस्माकं हि गृहे काचिद्धौण्डानामेति राक्षसे दिवारात्रौ समागम्य बालान् पीडयते बलात्। रक्षया कण्डकेनापि भेषजैर्वा नराधिप मन्त्रज्ञै परमाचार्यैः सा नियन्तुं न शक्यते। पौराणां वचनं श्रुत्वा रघुर्विस्मयमागतः विस्मयाविष्टहृदयः पुरोहितमथ ब्रवीत्। रघुर्वाच ढौण्डेति राक्षसी केयं किं प्रभावा द्विजोत्तम कथमेष नियन्तव्या मया दुष्कृतकारिणे। रक्षणात् प्रोच्यते राजा पृथिवीपालनात् पतिः अरक्षमाण पृथिवीं राजा भवति किल्बिषी। वसिष्ठोवाच शृणु राजन् परं गुह्यं यन्नाख्यातं मया क्वचित्। ढौण्डानामेति विख्याता राक्षसी मालिनः सुता। तया चाराधितः शम्भुरुग्रेण तपसा पुरा पीतस्तामाह भगवान् वरं वरय सुव्रते। यत्ते मनोभिलषितं तद्ददाम्यविचारितं ढौण्ढा प्राह महादेवं यदि तुष्टः स्वयं मम। न च वध्यां सुरादीनां मनोजानां च शङ्कर मां कुरु त्वं त्रिलोकेश शस्त्रास्त्राणां तथैव च। शीतोष्णवर्षासमये दिवारात्रौ बहिर्गृहे अभयं सर्वदा मे स्यात् त्वत्प्रसादान् महेश्वर। शङ्कर उवाच
एवमस्त्वित्येथोक्त्वा तां पुनः प्रोवाच शूलभृत् उन्मत्तेभ्यः शिशुभ्यश्च भयं ते सम्भविष्यति ऋतवृत्तौ महाभागे मा व्यथां हृदये कृताः एवं दत्त्वा वरं तस्यै भगवान् भगनेत्रः स्वप्ने लब्धो यथार्थार्थस्तत्रैवान्तर्हितोऽभवत् एवं लब्धवरासत्तु राक्षसी कामरूपिणी नित्यं पीडयते बालान् संस्मृत्य हरभाषितम् अडाडयेति गृह्णाति सिद्धमन्त्रं कुटुम्बिनी गृहेषु तेन सालोक्ये ह्यडाडेत्यभिधीयते एतत्ते सर्वमाख्यातं ढोण्डायाश्चरितं मया साम्प्रतं कथयिष्यामि येनोपायेन हन्यते अद्य पञ्चदशी शुक्ला फाल्गुनस्य नराधिप शीतकालो विनिष्क्रान्तः प्रातर्ग्रीष्मो भविष्यति अभयप्रदानं लोकानां दीयतां पुरुषोत्तम यताद्याशङ्किता लोका रमन्ति च हसन्ति च दारुजानि च खण्डानि गृहीत्वा समरोत्सुकाः योधा इव विनिर्यान्तो शिशवः सम्प्रहर्षिताः सञ्चयं शुष्ककाष्ठानाम् उपलानां च कारयेत् तत्राग्निं विधिवद्धृत्वा रक्षोऽग्नैर्मन्त्रविस्तरैः ततः किल शब्दैस्तालशब्दैर्मनोहरैः तमग्निं थे परिक्रम्य गायन्तु च हसन्तु च जल्पन्तु स्वेच्छया लोका निःशङ्का यस्य यन्मतम् तेन शब्देन सा पापा ओमेन च निराकृता अदृष्टघातैर्डिम्बाणां रक्षसे क्षयमेष्यति श्रीकृष्णोवाच तस्य ऋषेर्वचनं श्रुत्वा सनृप पाण्डुनन्दन सर्वं चकार विधिवत् उक्तं तेन च धीमता गता सा राक्षसी नाशं तेन चोग्रेण कर्मणा ततः प्रभृति लोकेऽस्मिन् नडाढाख्यातिमागता सर्वदुष्टापहोहोमः सर्वरोगोपशान्तिदः क्रियते स्यां द्विजै पार्थ तेन सा होलिकामता सर्वसारात्ये विश्वेयं पूर्वमासीत् युधिष्ठिर सारत्वात् फल्गुरित्येषा परमानन्ददायिनी अस्यां निशागमे पार्थ संरक्ष्य शिशवो गृहे गोमयेनोपसंलिप्ते सचतुष्के गृहाङ्गणे आकारयेच्छिशुप्रायान् खड्गव्यग्रकरान्नरान् ते काष्ठखण्डे संस्पृश्य गीतैर्हास्य खरैः शिशून् रक्षन्ति तेषां दातव्यं गुडं पक्वान्नमेव च एवं ढौण्डितमात्रस्य सद्दोषप्रशमं व्रजेत्
बालानां रक्षणं कार्यं तस्य तस्मिन् निशगमे। युधिष्ठिरोवाच प्रभाते किञ्जनैर्देव कर्तव्यं सुखमीप्सुभिः प्रवृत्ते माधवे मासि प्रतिपद्भास्करोदये। श्रीकृष्ण उवाच कृत्वा चावश्य कार्याणि संतर्प्य पितृदेवताः वन्दये धूलिकाभूतिं सर्वदुष्टोपशान्तये। मण्डिते चर्चिते चैव उपलिप्ते गृहाजिरे चतुष्कं कारयेत् श्रेष्ठं वर्णकैश्चाक्षतैः शुभैः तन्मध्ये स्थापयेत् पीठं शुक्लवस्त्रोत्तरच्छदम् अग्रतपूर्णकलशं स्थापयेत् पल्लवैर्युतम् साक्षतं सहिरण्यं च सितचन्दनचर्चितम् कलशस्याग्रतोदेय उपानहवरांशुकाः आसने चोपविष्टस्य ब्रह्मघोषेण भारत चर्चये चन्दनं नारी अव्यङ्गाङ्गासु लक्षणा पद्मरागोत्तरपटा श्रेष्ठां शुकविभूषिता असोधारां शिरोग्रे च दधि दूर्वाक्षतान्विताम् चर्चापयित्वा श्रीखण्डं आयुरारोग्यवृद्धये पश्चाच्च प्राशयेत् विद्वांश्च्युतपुष्पं सचन्दनम् मनाभवस्य सा पूजा ऋषिभिः सम्प्रदर्शिता ये पिबन्ति वसन्तादौ च्युतपुष्पं सचन्दनम् सत्यं हृदि स्तकामस्य तत्पूर्तिर्जायतेऽञ्जसा अनन्तरं द्विजेन्द्राणां सुतमागधबन्धिनां दद्याद्दानं यथाशक्त्या कामो मे प्रीयतामिति ततो भोजनवेलायां श्रुतं तत्प्राक्तनेहनी प्राश्नीयात् प्रथमं चान्नं ततो भुञ्जीत कामतः य एवं करोते पार्थ शास्त्रोक्तं फाल्गुनोत्सवम् अनायासेन सिद्ध्यन्ति तस्य सर्वे मनोरथाः अधयो व्याधयश्चैव यान्ति नाशं न संशयः पुत्रपौत्रसमयुक्तः सुखं तिष्ठति मानवः पुण्यपवित्रजयदां सर्वविघ्नविनाशिनी एषा ते कथिता पार्थ तिथीनामुत्तमा तिथिः वृत्ते तुषारसमये सितपञ्चदश्यां प्रातर्वसन्तसमये समुपस्थिते च सम्प्राश्य चोतकुसुमं सह चन्दनेन सत्यं हि पार्थपुरुषः स सुखी समास्ते सत्यं हि पार्थपुरुषः स सुखी समास्ते इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे फाल्गुनपूर्णिमोत्सववर्णनं नाम 32 उत्तरशततमोऽध्यायः।